अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। भारत-अरब-देशानां विदेशमन्त्रिणां द्वितीया मन्त्रणा अद्य नवदिल्ल्याम् आयोज्येत। 22 अरब-देशानां प्रतिनिधयः भवन्ति सम्मिलिताः। मन्त्रणायां भारत-अरब-सहयोगम् इतोपि संवर्धयितुं सहमतिविषये भवेत् बलम्। गृहमन्त्रिणः अमितशाहस्य पश्चिमबंगालयात्रा। विभिन्नेषु कार्यक्रमेषु भवेत् असौ सम्मिलितः। तत्र भारतीय जनता पार्टी इत्येतस्य दलस्य कार्यकर्तॄन् अपि सम्बोधयेत् गृहमन्त्री। मुम्बई महानगरे एनसीपी इत्येतस्य दलस्य महत्वपूर्णम् उपवेशनम् अद्य। विधानसभायाः अथ विधानपरिषदः समेऽपि सदस्याः भवेयुः उपवेशने सम्मिलिताः। विदेशवार्तायाम् ईरान संयुक्त राज्य अमेरिका देशयोः मध्ये प्रवर्तमाने संघर्ष स्थिति मध्ये ट्रम्प प्रशासनेन समेधिता सैन्यशक्तिः। ईरान देशेन पुनः संवाद समारंभाय प्रदत्तः संकेतः। तावत् मिसाइल इति कार्यक्रमे प्रतिरोधपरा अध्यर्थना निराकृता। क्रीडावार्तायां भारत न्यूजीलैंड दलयोः मध्ये पञ्चमान्तिम टी20 इति स्पर्धा अद्य तिरुवनन्तपुरं स्थले स्यात् क्रीडिता। प्राक् एव एतां क्रिकेट क्रीडा श्रृंखलां विजितवत् भारतीयं दलं साम्प्रतं विश्वकप इति प्रतियोगितायै अन्तिमरूपप्रदानमुद्दिश्य क्रीडार्थम् अवतरेत् प्राङ्गणे। साम्प्रतं वार्ताः विस्तरेण। नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र अद्य भारतारब विदेशमन्त्रिणां द्वितीया विशिष्टा मन्त्रणा संकल्पिता अस्ति। एषः अवसरः तदर्थमपि महत्वपूर्णः अस्ति यतः 10 वर्षाणां दीर्घकालिकप्रतीक्षायाः अनन्तरं भारतम् अरबदेशाः च एतस्मिन् स्तरे सम्मिलन्ति। इतः पूर्वं 16अधिक-2000 वर्षे बहरीन देशे प्रथमा मन्त्रणा संवृत्ता आसीत्। परं भारतम् एतत् आयोजनं प्रथमवारं क्रियमाणम् अस्ति। एतस्मिन् उपवेशने पश्चिमैशिया उत्तरवर्ती अफ्रीका इत्यनयोः क्षेत्रयोः 22 देशानां प्रतिनिधयः सहभागितां कुर्वन्ति। भारतं संयुक्तारबामीरात देशः च युगपद् अस्य सहाध्यक्षतां कुरुतः। एतस्य मञ्चस्य उद्देश्यं ऊर्जा, व्यापार, निवेश, क्षेत्रीय सुरक्षा प्रभृतिषु प्रकरणेषु रणनीतिकसहभागितायाः दृढीकरणम् अस्ति। एतस्मिन् उपवेशने अरबक्षेत्रवर्तिनः प्रायः सर्वे प्रमुखदेशाः उपस्थिताः भवेयुः। 6 अधिकानां च देशानां विदेशमन्त्रिणः स्वयम् उपस्थिताः स्युः। अथ कतिपयानां देशानाम् उपविदेशमन्त्रिणः अपि अत्र सहभागितां कुर्युः। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अद्य पश्चिमबंगालराज्ये भारतीय जनता पार्टी इति कार्यकर्तृभिः सह संवादं कुर्यात्। गतरात्रौ एव असौ कोलकातानगरं प्राप्तवान्, यत्र पश्चिमबंगालराज्यस्य भारतीय जनता पार्टी इत्येतस्य दलस्य अध्यक्षः सामिक भट्टाचार्यः, नेतृप्रतिपक्षः शुभेन्दुः अधिकारी, केन्द्रीयमन्त्री सुकान्त मजुमदारः अथ दलस्य अन्ये नेतारः तदीयं स्वागतं कृतवन्तः। पश्चिमबंगालराज्ये प्राप्ते सति असौ भाजपादलस्य मुख्यैः सदस्यैः सह अनौपचारिकम् उपवेशनमपि कृतवान्। अद्यतन प्रवासक्रमे असौ बैरकपुर इत्यत्र नॉर्थ परगना इत्यत्र कार्यकर्तृसम्मेलने सहभागितां कुर्यात्। ततः च बागडोगरा इत्यत्र सिलीगुड़ी विभागस्य कार्यकर्तॄन् अपि सम्बोधयेत्। तत्रैव केन्द्रीय गृहमन्त्री अमित शाहः असमराज्यस्य डिब्रूगढ़ स्थले द्वितीयं विधानसभा परिसरं समेत्य अनेकासां विकासपरियोजनानां लोकार्पणं शिलान्यासं च कृतवान्। सममेव असौ डिब्रूगढ़ स्थलं द्वितीय प्राशासनिक केन्द्रत्वेन स्थापनपरस्य प्रशासनस्य प्रयासानाम् अन्तर्गतं द्वितीय विधानसभा परिसरस्य आधारशिलामपि स्थापितवान्। कार्यक्रमं सम्बोधयन् अमित शाहः कांग्रेस दलम् आलक्ष्य उक्तवान् यत् कांग्रेस दलेन केवलं घोषणाः कृताः आसन्। असम प्रशासनेन तु राज्यस्य तीव्रगत्या विकासाय अनेके पदक्रमाः उत्थापिताः सन्ति।
हमने कांग्रेस की भी सरकारें देखी हैं, कई सारी घोषणाएं सिर्फ घोषणा बनकर रह जाती थी, मगर ये तो भाजपा सरकार है। हेमंत विश्व शर्मा ने घोषणा की 250 एकड़ में आसाम के दूसरे विधानसभा परिसर का शिलान्यास हुआ है। डिब्रूगढ़ वालों, आज पूरे भारत में मेरे डिब्रूगढ़ के वासी राजधानी आसाम के वासी माने जाएंगे। आप लोगों को बहुत बहुत बधाई। तत्रैव केन्द्रीयः गृहमन्त्री अमितशाहः असमराज्यस्य धेमाजी इत्याख्ये स्थले मिसिंग नामाख्ये सांस्कृतिके महोत्सवे सम्मिलितः अभवत्। एतं समारोहं सम्बोधयन् केन्द्रीय गृहमन्त्री कथितवान् यत् अवैध प्रवेशकान् रोद्धुम् इच्छन्ति चेत् आगामि निर्वाचने भाजपा इत्येतस्य दलस्य प्रशासनं रचयन्तु। अगर घुसपैठियों को रोकना है तो क्या करना? मैं नहीं कहता कि मेरे मिसिंग युवा हाथ में हथियार लेकर बॉर्डर पर घुसपैठियों को रोकने के जाए। ये काम हेमंत विश्व शर्मा की सरकार करेगी, आप चिंता मत करो। परंतु अगर आप घुसपैठियों को रोकना चाहते हो तो आने वाले चुनाव में फिर से एक बार भारतीय जनता पार्टी की सरकार बना दीजिए। एनसीपी अर्थात राष्ट्रवादी कांग्रेस पार्टी इत्येतेन दलेन अद्य मध्याह्ने 2:00 मुम्बई स्थिते विधानभवने महाराष्ट्र विधानसभायाः अथ विधानपरिषदः समेषां सदस्यानाम् एका महत्वपूर्णा मन्त्रणा समाकारिता अस्ति। सद्यः जातानां राजनीतिक घटनाक्रमाणाम् अनन्तरम् एषा एनसीपी इत्येतस्य दलस्य प्रथमा बृहत्तम विधायि मन्त्रणा आकल्यते। अवधेयं यत् एषा मन्त्रणा अजित पवारस्य असामयिक निधनस्य अनन्तरं प्रथमं तावत् आयोज्यमाना अस्ति। केन्द्रीय वित्तमन्त्री पदासीना निर्मला सीतारमणः नवदिल्ल्यां विश्व बैंक समूहस्य अध्यक्षम् अजय बंगा इत्येतं मिलितवती। अत्रान्तरे वित्तमन्त्रिणा विश्व बैंक समूहेन समं नवम कंट्री पार्टनरशिप फ्रेमवर्क इत्येतस्य स्वागतं कृतं, यद्धि भारत प्रशासनस्य विकसित भारतपरं संकल्प समानम् अस्ति। मेलनावधौ नेतृद्वयेन विकसित भारतस्य समर्थने भारत विश्व बैंक सहयोगम् इतोपि दृढयितुं चर्चा कृता। भारतीय जनता पार्टी इत्येतस्य दलस्य राष्ट्रीयाध्यक्षः नितिन नवीनः पदभारसम्भालनानन्तरं प्रथमं तावत् गोवानगरं प्राप्तवान्। तत्र गोवान्ताराष्ट्रिये विमानपत्तने मुख्यमन्त्री प्रमोद सावन्तः अथ अनेके दलस्य नेतारः तदीयं स्वागतं कृतवन्तः। तत्रैव भारतीय जनता पार्टी इत्येतस्य दलस्य राष्ट्रीयः अध्यक्षः नितिन नवीनः पणजी इत्यत्र स्थले प्रदेशस्य भाजपा इति दलस्य मुख्यगणेन आयोजितस्य उपवेशनस्य अध्यक्षतां कृतवान्। अत्र उपवेशने गोवा राज्यस्य मुख्यमन्त्री प्रमोद सावन्तः अथ दलस्य अन्ये अपि वरिष्ठाः नेतारः उपस्थिताः आसन्। विदेशमन्त्री डॉक्टर एस जयशंकरः फिलिस्तीन क्षेत्रस्य विदेशप्रकरणानाम् अथ प्रवासिप्रकरणानां मन्त्रिपदासीनां वर्सेन अगाबेकियन शाहीन इत्यनया समं समुपवेशनं कृतवान्। अत्रान्तरे गाजा शान्तियोजनां समेत्य क्षेत्रीय घटनाक्रमेषु विचारः जातः। सममेव द्वयोः नेतृद्वयेन तत्र देशयोः मध्यगतस्य विकाससहयोगस्य समीक्षां समाचर्य विकासगतिम् इतोपि समुन्नेतुं सहमतिः अभिव्यक्ता। तत्रैव विदेशमन्त्री सुब्रह्मण्यम जयशंकरः गतदिने नवदिल्ल्याम् अरब लीग इत्येतस्य महासचिवम् अहमद अबुल घीत इत्येतमपि मिलितवान्। सामाजिके सञ्जालपटले असौ लिखितवान् यत् मन्त्रणावधौ विभिन्नेषु क्षेत्रेषु मिथः सहयोगं सुदृढयितुं व्यापकचर्चा समाचरिता। डॉक्टर जयशंकरः कथितवान् यत् क्षेत्रे प्रवर्तमानेषु घटनाक्रमेषु अपि विचारविमर्शः सञ्जातः। एतदतिरिच्य विदेशमन्त्री डॉक्टर एस जयशंकरः कोमोरोस् इत्येतस्य विदेशमन्त्रिणं मुआये मुहम्मद इत्येतमपि मिलितवान्। मेलनावधौ स्वास्थ्य खेलाधारभूत संरचना क्षमता निर्माण सन्निभेषु क्षेत्रेषु सहयोगे चर्चा समाचरिता।
अत्रान्तरे उभौ अपि देशौ परस्परं सम्बन्धानां सुदृढीकरणाय नियमितसंवादस्य महत्त्वे अपि सहमतिः प्रकटिता। राष्ट्रवादी पत्रिकायाः पाञ्चजन्य इत्येतस्याः नवसप्ततितमं स्थापनावर्षम् उपलक्ष्य दिल्ल्याम् एकः विशेषकार्यक्रमः आयोजितः गतः। बात भारत की इति नामधेये एतस्मिन् कार्यक्रमे केन्द्रीय सञ्चारमन्त्री ज्योतिरादित्यः सिन्धिया मुख्यातिथित्वेन सम्मिलितः जातः। सफलां नवसप्ततिवर्षाणां यात्राम् उल्लिखितवान् अथ एतस्याः पत्रिकायाः राष्ट्रनिर्माणे योगदानमपि प्रशंसितवान्। 2014 में हमारे करीब 25 करोड़ इंटरनेट कनेक्शंस थे, आज 100 करोड़ से ज़्यादा हो चुके हैं। ब्रॉडबैंड कनेक्शन जो 2 Mbps से ज़्यादा होता है, उसके केवल 6 करोड़ कनेक्शन थे, आज 10 साल में 100 करोड़ से ज़्यादा कनेक्शन हो गए। मोबाइल की कनेक्टिविटी करीब 120 करोड़ की हो गई है। वॉइस का कॉस्ट जो 50 पैसे प्रति मिनट 2014 में होता था, आज 0.03 पैसे पर मिनट है। ईरान संयुक्त राज्य अमेरिका देशयोः मिथः संघर्षः प्रवर्तमानः अस्ति। ईरान देशेन स्पष्टीकृतमस्ति यत् सः संयुक्त राज्य अमेरिका देशेन सह संवादार्थं सिद्धमस्ति, परम् एषा निष्पक्षवार्ता भवेत् कथमपि पूर्वाग्रहः अत्र न स्यात्। एतेन सहैव ईरान देशेन मिसाइल इति कार्यक्रमे अवरोधपरा संयुक्त राज्य अमेरिका देशस्य अध्यर्थना निराकृता अस्ति। स्वसमकक्षीयेण तुर्की देशेन सह संवादं विधाय एकस्मिन् पत्रकार सम्मेलने ईरान देशस्य विदेशमन्त्रिणा अब्बास अराक्ची इत्येतेन एषा सूचना प्रकाशिता इति। क्रीडावार्तायां 20-प्रतिविंशति क्रीडाशृङ्खलायां भारत न्यूजीलैण्ड दलयोः मिथः पञ्चमी अन्तिमा च स्पर्धा अद्य तिरुवनन्तपुरम् इत्यत्र संकल्पिता अस्ति। एतस्यां हि क्रिकेट क्रीडाशृङ्खलायां स्पर्धात्रयं विजित्य भारतीयेन दलेन पूर्वमेव शृङ्खला जिता अस्ति। अद्य अन्तिमायां स्पर्धायां सहभागं कृत्वा अग्रे विश्वचषकप्रतियोगितायै सज्जता कुर्यात् भारतीयं दलम्। एतेन सहैव एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।